व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने तत्र तावत् अयं विचारः सञ्जातः यत् अयं मित् कथं स्यात्, किमर्थम् इदम् उच्यते। पूर्वं तु अयं विचारः सञ्जातः, तत्र तस्य विचारस्य विषये तत्र इत्थं विचारितं यत् अयं मित् अन्त्यात् अचः परः भवति, अथ च अचः अन्त्यात् परः इत्युच्यते स्थानयोगत्वस्य प्रत्ययपरत्वश्चापवादः इति तत्र लिखितमासीत्। षष्ठीयस्थानयोग इत्यस्य प्रत्ययः परश्च इत्यस्य अपवादः। यथा कुण्डानि वनानि अत्र नुम् भवति, नपुंसकस्य झलज इत्यनेन कुण्डानि वनानि इत्यत्र पयांसि अशांसि इत्यत्र भवति। अत्र स्थानयोगत्वस्य अपवादत्वम् अर्थात् षष्ठीयस्थानयोग इति सूत्रं प्रवाद्य अनेन तन्त्यात् अचः परः नुम् भवति। प्रत्ययपरत्वस्य उदाहरणं भिनति छिनति दत्तम् आसीत्। अत्र एवमपि शंका कृता यत् अपवादस्य यद् यः विचारः भवति तत्र कुण्डानि वनानि इति तु भवितुमर्हति, किन्तु यत्र नास्ति सम्भवः यदयम् अचः अन्त्यात् परश्च स्यात् स्थाने चेति तदा यशांसि पयांसि इत्यत्र कथं स्यात्। एतस्मिन् भाष्यकारः कथितवान् यत्र सर्वत्र असम्भव विषये एव तत्र अपवादः न भवति, यत्र कुत्रापि तत्र सत्यसम्भवेपि बाधनं भवति। यदा कस्मिंश्चित् वस्तुनि तत्र दान विषये विचारः भवति, तस्मिन् विषये तत्र प्रथम दानस्य अपवादः द्वितीयं दानं भवति। यथा लौकिक दृष्टान्त विषये भाष्यकारः उपन्यस्तवान् दधि ब्राह्मणेभ्यो दीयतां तक्रं कौण्डिन्याय। यद्यपि कौण्डिन्यः अपि ब्राह्मणः यदा सर्वेभ्यः ब्राह्मणेभ्यः दधि दीयते, तेन रूपेण दधिदानस्य उद्देश्यं कौण्डिन्यः अपि भवितुमर्हति, किन्तु तक्रं कौण्डिन्याय इति कथनेन यद्यपि दधिदानान्तरम् अपि तक्रदानं सम्भवं वर्तते, तथापि तक्रदानस्य विशेषेण उल्लेखात् अत्र दधिदानं तत्र बाधितं भवति इति कृत्वा अत्र अबाधत्वात् दधिदानं प्रबाद्य तक्रदानमेव कौण्डिन्याये क्रियते। एवं रूपेण विचारः तत्रागतः। एवमेव अत्रापि तथैव क्रियते। अत्र यद्यपि तत्र सम्भवं भवति, तथापि अबाधत्वात् एतानि शास्त्राणि अनेन शास्त्रेण
बाध्यन्ते। एवं विचारः पूर्वदिने सञ्जातः। अद्य विचारः यः वर्तते तस्मिन् सूत्रे तत्किञ्चित् भिन्नम्। अत्र वार्तिकमस्ति अन्त्यात् पूर्वो मश्चेर्मिदनुषङ्ग संयोगादिलोपार्थम्। अर्थात यद्यपि मिदचोन्त्यात् परः अतः अच्र इति निर्धारणे षष्ठी वर्तते, अत्रता एक वचनमपि अचः इति तत्र अविवक्षितं वर्तते। अतएव एतस्य सूत्रस्य वृत्तिः लिखिता वर्तते अचा मध्ययोन्तः स आदिर्यस्य तस्य अन्त्यावयवः मित् स्यात् एवं भूतः विचारः सञ्जातः। अनया रीत्या विचारे सति तो अन्त्यात् अचः परः तस्य समुदाय से अवयवः मित् भवति इति विचारः। किन्तु मस्य धातुः भवति, मस्य धातुः तत्र अन्त्यः अच भवति, मकार घटकः अकारः, तत्र नुम् चेत् स्यात् तर्हि मगनः इति रूपस्य सिद्धिः न स्यात्। तत्र भाष्यकारः अग्रे भवत् कथयति अतएव अत्र किञ्चित् विशेषः करणीयः। कश्च विशेषः करणीयः? मस्य धातोः अन्त्यात् पूर्वः मिद् वक्तव्यः। यद्य सर्वत्र मित् भवतु नाम अन्त्यात् अचः परः, किन्तु अत्र मस्य धातोः अन्त्यात् पूर्वः मित् भवतु एवं रूपेण किञ्चित् वचनं कल्पनीयम्। तत्र प्रश्नः भवति बहुधस्य वचनस्य कल्पनस्य का आवश्यकता वर्तते? समादधाति तत्र आचार्यः अनुषंग संयोगादिलोपार्थम्। अनुषंगलोपार्थम् संयोगादिलोपार्थं च। अनुषंग इति शब्दस्य कः अर्थः? तो अनुषंग इति शब्दस्य अर्थः भवति उपधा नकारस्य अनुषंग इति संज्ञा वर्तते प्राचीनवैयाकरणानां। प्राचीनवैयाकरणाः उपधा नकारस्य नाम अनुषंग इति वदन्ति। अतएव अत्र अनुषंग लोपार्थम इत्यत्र उपधाभूत नकारस्य लोपार्थम। यदात्र सूत्रं भवति सर्वस्थाने च असंबुद्धौ अत्र ने एव न तत्र एव नास्ति। तत्र अनुषंग लोपार्थम इत्यत्र तत्र न लोपः प्रातिपदिकान्तस्य। तो अत्र न लोपः प्रातिपदिकान्तस्य नकारस्य तत्र अन्त्यस्य लोपः भवति। अत्र उभधाभूतस्य अनिदितां हृदयाय किङ्गित् इति सूत्रेण नकारस्य लोपः भवति। अत्र मस्य धातोः अनुषंगलोपार्थं यत् नुम् अन्त्यात् पूर्वं क्रियते तत्र कथं तस्य उपयोगिता सिद्ध्यति, किंच प्रयोजनं तत्र वर्तते। भाष्यकारः तत्र उदाहरति मग्नः मग्नवान्। मस्य धातुः समातक्ता प्रत्ययः पक्षे तवतु प्रत्ययः। तो मश्चता मश्च तवत् इति भवति। अत्र मस्य धातोः अत्र नुम् भवति तत् अन्त्यात् पूर्वः। तो मस न ज त इति भवति। अत्र नकारस्य अनिता हृदय किङ्गिति सूत्रेण लोपः भवति। सकारस्य च स्को संयोगाद्योरन्ते च इति सूत्रेण लोपः भवति। तेन मज त इति सिद्ध्यति। अत्र
जकारस्य कुत्वेन अत्र मग इति भवति, तकारस्य नकारे नकारादेशे सति मग्न इति जायते एवं मग्नवान मग्नवत् इति भवति, स्वादिकारे सति मग्नः मग्नवान् इति रूपं जायते। अत्र चेत् एतत् वार्तिकं न क्रियते, तद् वचनं न क्रियते, तर्हि मग्नः इति रूपस्य मग्नवान् इति रूपस्य सिद्धिर्न भवेत्। समाध्येतोः एतत् वार्तिकं व्यवस्थापकत्वेन कल्पनीयम्, अन्त्यात् पूर्व मस्जिर मिदन संगोल अन्त्यात् पूर्व मस्जिर मिद वक्तव्यः इति रूपेण। यतोहि लोपो अयं विकल्पेन भवति इति कृत्वा यदा तत्र नुम् तत्र विकल्पेन भवति, यदा नुम् न भवति एवं नास्ति, यदा तत्र लोपः न भवति अस्यावस्थायां मंक्ता मंक्तुं मंक्तव्यम् इति रूपं जायते। तो संयोगादि लोपार्थम अत्र मंक्ता इति स एव मस्य धातुः, तस्मात् अत्र त्रिच प्रत्ययः तुमुन् प्रत्ययः तव्यत् प्रत्ययः रूपत्रयं दत्तं वर्तते, मंक्ता मंक्तुं मंक्तव्यम् इति। अत्र कथं सिद्ध्यति? मस्य धातुः अत्र त्रिच प्रत्ययः तुमुन् प्रत्ययः तव्यत् प्रत्ययः, मश्च त्रि मश्च तुम मश्च तव्य इति अवस्था भवति। अत्रापि नुम् क्रियते अन्त्यात् पूर्वं, तो मस् न ज तुम मस् न ज त्रि मस् ज न तव्य इति भवति, मस् न ज तव्य एवं रूपेण। अत्र स्को संयोगाद्योरन्ते च सूत्रेण अत्र सकारस्य लोपः भवति, तो मंज इति भवति, मन ज त्रि मन ज तुम मन ज तव्य। अत्र जकारस्य कुत्वे नकारस्य अत्र नश्य पदान्तस्य झलित सूत्रेण अनुस्वारे परसवर्णे च कृते सति मंग त्रि मंग तुम मंग तव्य, ककार गकारस्य चर्ते सति मंत्री मंक्तुम मंक्तव्यम मंक्तव्य इति भवति, अनन्तरं स्वादिकारे कृते सति मंक्ता मंक्तुम मंक्तव्यम इति जायते। अत्र मग्नः मग्नवान् इति उदाहरणं यद्यपि अत्र कार्यद्वयमपि जायते, नुमपि भवति अथ च स्को संयोगदरन्ते च इति सूत्रेण अत्र सकारस्य लोपोऽपि भवति, किन्तु अत्र का हानि स्यात् चेत् नुम् तत्र अत्र अन्त्यात् पूर्वः न स्यात्, तदुच्यते चेद् अन्त्यात् पूर्वः न स्यात् तर्हि मग्नः मग्नवा इत्यत्र नकारस्य श्रवणं स्यात्, नकारस्य लोपः न भवितुमर्हेत्, यतोहि तत्र ऊधारूपेण तस्य स्थितिर्न भवेत्। अथ च मंक्ता मंक्तुम् इत्यस्यापि निषिद्धिः स्यात्। कथम्? अत्र संयोगादिलोपः नकारस्यैव स्यात्, सकारस्य न स्यात्, तेन मग्नः मग्नवान् इत्यस्यापि रूपस्य सिद्धिर्न स्यात्, मंक्ता मंक्तुम् इत्यस्यापि रूपस्य सिद्धिर्न स्यात्। समाध्येतोः एतत् वार्तिकम् अवश्यमेव स्वीकरणीयम्। अपरं च उदाहरणं भवति भर्जिमर्च्योश्च, अर्थात भर्जिमर्चि मर्चि भर्ज धातु मर्ज धातु मर्च धातु, अत्रापि अन्त्यात् पूर्वः
मित् वक्तव्यः इत्यपि कथनीयम्। अत्र प्रयोगाः दत्ताः सन्ति। प्रयोगद्वयमत्र दत्तं वर्तते। भरुजा मरीचयः। अनयोः प्रयोगयोः सिद्धिः कथं भवेत् तावत् विचारणीयम्। भृजि भर्जने धातुः वर्तते। तस्मात् औणादिकः अचि प्रत्यय कृते सति तत्र भृजि अ इति भवति। अत्र जकारात् पूर्वम् उगागमः भवति। गुणे कृते सति भर उ ज वर्णसम्मिलने भरुज इति भवति। अत्र भरुज इति भवति। तो ऊम इत्यस्य आगमः भवति। अयं मित् चेत् अन्त्यादचः परः स्यात् तर्हि अत्र ण्यन्त या भर्जि धातुः भवति। ण्यन्त भर्जि धातुः अत्र गृह्यते। तदा अत्र भकार घटकः यः अकारः तस्मात् परः स्यात्। तेन भरूजा इति रूपस्य सिद्धिर् न स्यात्, अपितु भोर्जा इति रूपस्य सिद्धिः स्यात्। इष्यते तु अत्र एवमस्ति। भृजि भर्जने धातुः तस्मात् औणादिकः अच प्रत्ययः अनन्तरम् अर्धातु संज्ञां जातायां सार्वधातु तत्र पुगन्त लघुस्थितेन गुणे रपरे कृते सति भर्ज इत्यवस्थायां ऊम इत्यस्य आगमः भवति चेत् अत्र मित् ऊम अन्त्यात् अचः परः स्यात् तर्हि भा घटकात् अकारात् परः स्यात्। तेन भोर्ज इति रूपं स्यात्। भरुजा इति रूपं न स्यात्। अतएव अन्त्यादचः परः न भवेत्, अपितु अन्त्यात् पूर्वः स्यात्। अत्र अन्त्यः भवति जकार तस्मात् पूर्वः भवति ऊम। तेन भ र ऊम ज इत्यवस्थायां अनुबन्धलोपे वर्णसम्मेलने कृते सति भरूच स्त्रीत्वविवक्षायां भरूजा इति जायते। मरीच इत्यत्र मर्च शब्दार्थी इति धातुः चौरादिकः धातुः वर्तते। ण्यन्तः वर्तते। तेन अत्र मर्चि इति वर्तते तस्य स्वरूपम्। तस्मात् एकं सूत्रं वर्तते अच इह। अजन्तात् धातुः इह प्रत्ययः भवति। अत्र मर्चि इति धातुः मर्चयति इति मरीचिः इति रूपं जायते। अत्र इ प्रत्ययः भवति। तेन मर्च इ इति जायते। अत्र णेरण्डि इत्यनेन तत्र णकारस्य लोपे चकारात् पूर्वम् ईमागमस्य प्राप्तिर्भवति। अत्र अन्त्यात् पूर्वः इति न उच्यते चेत् तर्हि ईम् इति मा घटकात् अकारात् परः ईम् इति आगमः स्यात्। तेन अत्र गुणे कृते मेर्चिः इति रूपं स्यात्, मरीचिः इति रूपं न स्यात्। तेन अत्र कथ्यते अन्त्यात् पूर्वः मिद्वाच्यः भर्जि मर्च्यो। अनेन किं जायते? अनेन यदा तत्र अन्त्यात् पूर्वः भवति तदा चकारात् पूर्वः भवति ईम् इति। तो मर ई च इ इति भवति। वर्णसम्मेलने मरीचि इति जायते। बहुवचने तत्र जसि मरीचयः इति रूपं भवति। एवं रूपेण अत्र विचारः जायते। तो इत्थम् अत्र विचारः। भाष्यकारः कथयति यत् अन्त्यात् पूर्वं मस्जेर् मिद् वक्तव्यः इति तु वाक्यं करणीयम्। यतोहि एतत् वाक्यं विना तत्र प्रयोगसिद्धिः न भवितुमर्हति।
किंतु भर्जिमर्च्योश्च इति यद् वाक्यं तन्न स्वीकरणीयम्। कथम? भाष्यकारः कथयति न वक्तव्यः सतर्हि वक्तव्यः न वक्तव्यः निपातना सिद्धम्। किं निपातनम्? उच्यते भरुजा शब्दः अंगुल्यादिषु पठ्यते, मरीच शब्दो बाह्वादिषु पठ्यते। तो तत्र यथा पाठम स्वीकृत्य तत्र ईम आगमः ऊम आगमः यह अत्र विधीयते। ऊम इति आगमः भरुजा इत्यत्र, ईम इति आगमः मरीच इत्यत्र। तो उभयत्र स आगमः निपातनात् तत्र सिद्धः भवति। तदर्थम् एतत् कल्पनं या एतस्य कार्यस्य सिद्धये तत्र भिन्नस्य वाक्यस्य स्वीकारस्य आवश्यकता नास्तीत्यर्थः। तो एवं भूता विचारः अत्र संजातः, अर्थात अत्र मस्य धातु विषये पृथक वाक्यं स्वीकरणीयमेव मिथ्योन्त्यात् परहित सूत्रेण तस्य समाधानं न भवितुम् अर्हति। इत्थं कश्चन विचारः अत्र भगवता भाष्यकारेण विहितः। अन्यः विचारः अनन्तरम् आगच्छति। किं पुनरयं पूर्वान्तः आहुषित परादिः आहुषित अभक्तः। अर्थात यह मित आगमः क्रियते स आगमः कस्य अवयवः भवति? पूर्वस्य अवयवः भवति, परस्य वा अवयवः भवति, आहुषित कस्यापि अवयवः न भवति, स्वतन्त्रः तिष्ठति, समुदायस्य अवयवः भवति। न तु पूर्वभागस्य न तु परभागस्य, अपि तु समुदायस्य अवयवः भवति। किम एतस्य तात्पर्यम्? अभक्तः अभक्तानां कस्यापि न तु पूर्वस्य न परस्य, अत्र कस्यापि तत्र अवयवः भवति। अतएव पुनः तत्र आक्षेपः भवति, कथं वा अयं पूर्वान्तः स्यात्, कथं वा परादिः स्यात्, कथं वा अभक्तः। अर्थात कथं तत्र पूर्वान्त अर्थात पूर्वस्य अन्त्यावयवः भवति, अथवा परस्य आद्यवयवः भवति, अथवा कस्यचित् न तु पूर्वस्य न तु परस्य कस्यापि अवयवः न भवति। अनेन किम् आयातम्? तो समादधाति भाष्यकारः, तत्र क्रमशः अत्र विचारः क्रियते। यत् किम् अयम् अभक्तः, किम् अयं पूर्वान्तः, किम् अयं परादिः, एवं रूपेण अत्र विचारः पृथक् पृथक् भाष्यकारः करोति। अतएव कस्यात्र विशेषः, अर्थात भवतु नाम कस्यापि अवयवः स्यात्, पूर्वस्य वा भवेत्, परस्य वा भवेत्, समुदायस्य वा भवेत्, कस्य भवेत्, अभक्तानां कस्यचित् न तु पूर्वावयवः, न तु पूर्वस्य अवयवः, न तु परस्य आद्यवयवः, पूर्वस्य अन्तावयवोऽपि नास्ति, तेन समुदाय घटकत्वात् केवलं समुदायावयवः तिष्ठति। एवमपि कश्चन विचारः तत्र कर्तुं शक्यते। तद्रीत्या अत्र क्रमशः भाष्यकारः विचारयति कश्चात्र विशेषः इत्यनेन। अभक्ते दीर्घ नलोपस्वर णत्वानुस्वार शीभावाः चेत् अयं मित् तत्र न तु पूर्वस्य अवयवः भवति, पूर्वस्य अन्त्यावयवः न भवति, परस्य आद्यवयवः न भवति, अभक्तः तिष्ठति चेत् तर्हि दीर्घविधाने दोषः, नलोपविधाने दोषः, स्वरविषये दोषः, णत्वविषये दोषः, अनुस्वारविषये दोषः, शीभावविधानविषये दोषः, एवं भूताः दोषाः अत्र प्राप्नुवन्ति। प्रथमः तत्र दीर्घविषये दोषः। यद्यभक्तः दीर्घत्वं न प्राप्नोति, कुण्डानि वनानि नोपधायाः श्रवणस्थानञ्च सम्बुद्धो इति दीर्घत्वं न प्राप्नोति। कुण्डशब्दः वनशब्दः नपुंसकलिङ्गः, तस्मात् बहुत्वविवक्षायाम् अत्र
तत्र जस प्रत्ययः तस्य स्थाने जससु इति शी आदेशः शीर्षस्थाने सर्वनामस्थान संज्ञा। अत्र नपुंसकस्य झलचः इति सूत्रेण नुमागमः भवति। तेन कुंड न इ वन कुंड न इ वन न इ इति भवति। अत्र भक्तश्चेत् तर्हि यद्यपि अत्र उभधा संज्ञा भविष्यति अलोन्त्यात् पूर्व उभधा इति सूत्रेण, किन्तु अत्र सर्वनामस्थाने च संबुद्धो इति सूत्रेण अत्र दीर्घः न स्यात्। नोपधा इति सूत्रस्य अत्र अनुवृत्तिर्भवति, तो नान्तस्योपधाया दीर्घः स्यात्। तो अत्र दीर्घः न भवितुम् अर्हति। कथं? यतोहि सः अवयवः नास्ति। समाध्येतोः अत्र नान्तमङ्गं न भवति, अतः दीर्घस्य प्राप्तिर्न जायते। अतः अत्र दीर्घप्राप्तये एतस्य पूर्वस्य अन्त्यावयवत्वेन स्वीकारः आवश्यकः भवति। एवं न लोपः न सिद्ध्यति, न लोपश्च न सिद्ध्यति। अग्ने त्रीते वाजिना त्रिषडस्था ताता पिण्डानाम् एते प्रयोगाः सर्वे वैदिक प्रकरणस्य सन्ति। तत्र त्रीणि इति भवति, तानि तानि पिण्डानाम् इति जायते। अग्ने त्रीते वाजिना त्रिषडस्था इत्यत्र अग्ने त्रीणि ते वाजिना त्रीणि षडस्था इति वाक्यं भवति। एकं सूत्रं वर्तते शेष छन्दसि बहुलम् इति सूत्रेण अत्र शी इत्यस्य लोपः भवति। तेन शी इत्यस्य लोपे सति त्रीन् इति भवति, तान् तान् इति भवति। नकारस्य न लोपः प्रातिपदिकान्तस्य सूत्रेण लोपे सति अग्ने त्रीते वाजिना त्रिषडस्था ताता पिण्डानाम् इति जायते। अत्र लोपः प्रातिपदिकस्य सूत्रेण लोपस्य लोपः भवति इति सम्पादितम्। अत्र अभक्तं चेत् स्यात् तत्रापि यः नकारः स नपुंसकस्य झलचः इति सूत्रेण नुमागमे सति विहितः वर्तते, नुम् नकारः। अभक्तश्चेत् स्यात् तत्रापि तत्र अत्र शेष छन्दसि बहुलम् इति सूत्रेण शकारस्य लोपे सति अत्रापि उपधा संज्ञायाः अभावात्, यतो उपधा इत्यतलोन्त्यात् पूर्व उपधा, अत्रापि नान्तोपधायाः अभावात् अत्रापि न लोपः प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य न लोपः स्यात्। तो प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य तदन्त्यावयवस्य नकारस्य तदन्त्यावयवत्वमेव तेन तस्य ग्रहणं न स्यात्। एवं दोषः अत्र। स्वरः स्वरश्च न सिद्ध्यति। सर्वाणि ज्योतिंषि, अस्य सर्वाणि इत्यत्र सर्वस्य सुपि, तो शब्दात् भीतः यः सुप् प्रत्ययः सः उदात्तः भवति। यतोहि अनदात्तं सुप्पितौ इति सूत्रेण यः पित् प्रत्ययः यः तत्र सुप् प्रत्ययः सः अनुदात्तः भवति। सर्वस्य सुप् इति सूत्रेण तत्र आद्युदात्तता जायते, किन्तु अत्र नकारस्य अभक्तत्वात् अत्र उदात्तत्वं न स्यात्। एवं अत्र दोषः नकारस्य मध्ये व्यवधानात् चेत् तत्र भक्तः भवति तर्हि सः सर्व इत्यस्य अवयवः स्यात्। ततः अव्यवहितः यः सुप् तस्य उदात्तता स्यात्। तो अत्र नुमा सुप् व्यवधानात् अत्र स्वरस्य सिद्धि न भवेत्। अणत्व विषये अणत्वं च न सिद्ध्यति। माशबापाणि व्रीहिबापाणि, तो माशबापाणि व्रीहिबापाणि इत्यत्र किमस्ति? अत्र माशाः उप्यन्ते यस्मिन् येषु कुलेषु तानि माश वापाणि कुलानि व्रीहिवापाणि कुलानि भवन्ति। अत्र बहुव्रीहि समासः वर्तते। अत्रापि नपुंसकत्व विवक्षायाम् अत्र यदा नुम् भवति
नूमि दीर्घे च कृते सति माशवापानि व्रीहिवापानि इति भवति। प्रातिपदिक नुम विभक्तिषु च इति सूत्रेण तत्र णत्वं भवति। तो अत्रापि उत्तरपदस्य प्रातिपदिकान्तः तत्र नकारः गृह्यते। अत्र यदा अभक्तः नकारः वर्तते तदा तत्र यः नुम् वर्तते तेन प्रातिपदिका नुविभक्तिषु इति सूत्रेण अत्र नकारस्य णत्वं न स्यात्, यतोहि नुम् अयम् अभक्तः वर्तते। अत्र पूर्वान्ते चेत् तत्र प्रातिपदिकान्त नकारस्य इति सिद्धः स्यात्। परादौ तत्र विभक्ति नकारस्य तदा तत्र नकारस्य णत्वं भवितुमर्हेत्। यतोहि अत्र प्रातिपदिक विषय तत्र प्रातिपदिकस्य अन्त्यावयवः यः नकारः, विभक्तेः तत्र आद्यवयवः नकारः नुम् घटकः, तर्हि अत्र णत्वं स्यात्, किन्तु अभक्तः वर्तते अयम्। अतः न तु पूर्वान्तत्वेन तस्य ग्रहणं भवति, न तु परादित्वेन तस्य ग्रहणं भवति। इति कृत्वा प्रातिपदिकान्त नुम् विभक्तिषु च इति सूत्रेण णत्वविधानं न स्यात्। अनुस्वारः अनुस्वारश्च न सिद्ध्यति यदा द्विषन्तपः परन्तपः। अत्र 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 द्विषन्तपः परन्तपः तत्र खच् प्रत्ययः वर्तते। तेन अर्धुषन्तस्य मु इति सूत्रेण मुम् विधानं भवति। तेन द्विष मुम् तप अ इत्यवस्थायाम् अनुबन्धलोपे श्रुते द्विषम तप इत्यत्र मकारस्य मोनुस्वार इति सूत्रेण अनुस्वारस्य प्राप्तिर्भवति। अत्र भक्तत्वात् अयं पदान्तनकारः न स्यात्, फलतः अत्र मकारस्य अनुस्वारः न भवितुमर्हति। भाष्यकारः कथयति अत्र अनुस्वार विषयः अयं दोषः अत्र नास्ति। कथं? नश्चापदान्तस्य झलि इति सूत्रेण अनुस्वारः अत्र भविष्यति, अर्थात् अत्र दोषः नास्ति। तदा भाष्यकारः कथयति नपुंसकस्य नश्चापदान्तस्य झलि अत्र अपदान्तस्य नकारस्य मकारस्य च अनुस्वारः भवति झलि परे। एवं कुत्रापि एवं भूतमपि उदाहरणं स्यात् यत्र झल् परे नास्ति। यथा वहं लिह्यते अभ्रं लिह्यते इति विग्रहे अत्रापि यदा खच् प्रत्ययः भवति मुम् भवति। अत्र ली घटकः यः लकारः सः झल् प्रत्याहारे नास्ति। फलतः अत्र झल् परभावात् अत्र अनेन सूत्रेण नश्चापदान्त झल् अनुस्वारः इति सूत्रेण अत्र अनुस्वारः न भवितुमर्हति। तदर्थं तु मोनुस्वार इति सूत्रेणैव अनुस्वारः करणीयः स्यात्, स च अत्र अभक्तत्वात् न भवितुमर्हति इति कृत्वा अयमपि दोषः भवत्येव। शीभावश्च न सिद्ध्यति त्रपुणी जतुनी तुम्बुरुणी। अत्र त्रपु शब्दः जतु शब्दः तुम्बुरु शब्दः नपुंसकलिङ्गः। तस्मात् अत्र औ प्रत्ययः भवति, नपुंसकात् चेतेन शी इति आदेशः भवति। अत्र अनेन सूत्रेण नुम् भवति, तेन त्रिपुणी जतुनी तुम्बुरुणी इति भवति। तो नपुंसकात् उत्तरस्य अङ्गः शी भावः भवति इति अयं नियमः। अत्र त्रिपु औ जतु औ तुम्बुरु औ इति अवस्था जायते। इत्यस्याम् अवस्थायामेव नपुंसकस्य झलचः इति सूत्रेण अत्र नुमागमः स्यात्। तेन त्रपु नुम् औ जतु नुम् औ तुम्बुरु नुम् औ इत्यवस्थायाम् अनुबन्धलोपे च कृते सति अत्र नपुंसकाच्च इति सूत्रेण औङ्गः शीभावः यः प्राप्नोति स न स्यात्। कथं? मध्ये नकारस्य व्यवधानात् तेन नपुंसकादुत्तरस्य औङ्गः अभावात् अत्र शीभावः न स्यात्। अस्मात् हेतोः अभक्तः अयं मित् न करणीयः,
अनेन स्पष्टं भवति। अग्रे तत्र एवं भूतः अपि कश्चन प्रश्नः भवितुमर्हेत्, यतो हि त्रपु औ जतु औ तुम्बुरु औ अत्र नपुंसकात् चेत् नपुंसककथनात् पूर्वं परत्वात् तत्र शी भावः एव प्रथमं स्यात्, अनन्तरं नुम् स्यात्, तर्हि न कश्चन दोषः। अत्र उच्यते यद्यपि अत्र अङ्गः शी भावः भवितुमर्हति, किन्तु अत्र नुम् यद् वर्तते सः नित्यः अपि वर्तते, परोपि वर्तते। तो नित्यत्वात् परत्वात् अत्र पूर्वं नुमः विधानमेव भवति, अनन्तरं जशः शी भावः भवितुमर्हति, तदा दोषः आपतत्येव इति विचारः। एवं तर्हि पराधिः करिष्यते। तो अनेन किम् आयातम्, अनेन विवेचनेन यत् अत्र अभक्तः मित् न कर्तुं शक्यते, एते दोषाः तत्र दत्ताः सन्ति भगवता भाष्यकारेण। एवं तर्हि पराधिः करिष्यते, अर्थात् परस्य आद्यवयवः भवति अयं मित्। तदा उच्यते परादौ गुणवृद्ध्यौ त्वदीर्घनलोपानुस्वार शीभावे नकार प्रतिषेधाः। अर्थात यदि पराधिः करणीय, पराधिः यदि स्वीक्रियते तर्हि गुणः प्रतिषेध्यः, गुणस्य प्रतिषेधः करणीयः। कुत्र? यथा त्रपुणे जतुने तुम्बुरुणे इत्यत्र। त्रपु शब्दात् जतु शब्दात् तुम्बुरु शब्दात् ङे प्रत्ययः भवति। त्रपु ए जतु ए तुम्बुरु ए। अस्याम् अवस्थायाम् अत्र नुमिसति, अत्र नपुंसकस्य झलच इति सूत्रेण ने इकोचि नुम् विभक्तौ इति सूत्रेण अत्र नुमिसति। त्रपु ने जतु ने तुम्बुरु ने इति जायते। अत्र अयं नुम् यदा पराधिः क्रियते तर्हि सः अत्र विभक्त्यवयवः स्यात्। ङिति परे अत्र ङिति तत्र ङे तत्र ङित् वर्तते। अत्र त्रपु जतु तुम्बुरु इति शब्दानाम् इकारान्तत्वात् अत्र घी संज्ञा स्यात्, शेषो घ्यसक् इति सूत्रेण। घेर्ङित् इति सूत्रेण अत्र गुणः स्यात्। तेन त्रपुणे इत्यस्य स्थाने त्रपोणे जतोने तुम्बुरोणे इति स्यात्। समाद्धेतोः अत्र गुणवारणाय एतस्य परादित्वकथनम् उचितं नास्ति। यदा पराधी न स्यात् तदेव गुणनिषेधः स्यात्। अनन्तरं वृद्धिविषयेपि चिन्तनमस्ति। वृद्धिः प्रतिषेध्या अतिसखीनि ब्राह्मणकुलानि। तो अतिसखीनि ब्राह्मणकुलानि अत्य संख्योर संबोध इत्यनेतद्भावे अचोणिति सूत्रेण तु वृद्धिः प्राप्नोति। कथम्? अत्र वृद्धिः प्रतिषेध्या। कथं वृद्धिः प्राप्नोति? यतो हि अतिसखि शब्दादपि यदा अत्र जस् प्रत्ययः क्रियते तस्य स्थाने शी इति आदेशे कृते सति अतिसखि इत्यवस्थायां नुमि कृते नपुंसकझलझ इति सूत्रेण अति सखिन इत्यवस्थायां अत्र किं स्यात्? अत्र सख्योर संवृत्ति निर्दुद्भावः स्यात्। यतो हि स विभक्त्यवयवः भवति। तस्मिन् तत्र णित्वद्भावस्य सत्त्वात् णिति परे अचोणि सूत्रेण अत्र वृद्धिः स्यात्। अत्र तेन इकारस्य स्थाने ऐ इति वृद्धिः स्यात्। निष्ठस्य प्रयोगस्य प्राप्तिः स्यात्।
एवमेव औत्व प्रतिषेध विषय औत्वं च प्रतिषेध्यं त्रिपुणि जतुनि तुम्बुरुणि। अत्र किम्? अत्र त्रपु शब्दः, जतु शब्दः, तुम्बुरु शब्दः। सप्तमी एक वचने ङीति विभक्तिर्भवति। तत्रापि कोचन विभक्ति सूत्रेण नुमि कृते सति यदा पराधि स्यात् तर्हि अच्छघेः इति सूत्रेण घी संज्ञायां जातायां तत्र अत्र किं स्यात्? विभक्तेः स्थाने तत्र औ स्यात्। अथ च प्रकृतेः तत्र अकारान्तादेशः स्यात्। तेन त्रपौ जतौ तुम्बुरौ इति रूपं स्यात्। अत्र एवं रूपम् अनिष्टं रूपं स्यात्। अतः औत्वस्य प्रतिषेधनार्थम् अत्र युद्भ्याम् औद अच्छघेः एवं रूपेण तत्र स्वरूपं वर्तते। युद्भ्याम् इत्यस्य औत् इत्यस्य च अच्छघेः इति सूत्रेण वृत्तिर्भवति। तेन इकारात् उकात् परः यः औ तस्य स्थाने तत्र इकारात् परः यः ङी तस्य स्थाने तत्र औ भवति। गृहे च तत्र अत् भवति। एवं रूपेण तस्य रूपं स्यात्। दीर्घस्य विषयेपि दीर्घत्वं च न सिद्ध्यति। कुण्डानि वनानि, अत्र दीर्घः न स्यात्। कथम्? अत्र कुण्डान् इ वनान् इ अत्र यदा नकारः तत्र परस्य अवयवः स्यात् तर्हि नान्तोपधात्वेन तस्य अकारस्य ग्रहणं न स्यात्। यतोहि अत्र नकारः तत्र तु तस्य अवयवः नास्ति, तर्हि नान्तोपधात्वं कथं स्यात्? तेन सर्वथा च सम्बद्धो इति सूत्रेण दीर्घः न स्यात्। तदा उच्यते भवतु नाम नानेन भवतु सुपिच इति सूत्रेण तत्र दीर्घः स्यात्। अतो दीर्घो य इति सूत्रस्य तत्र अनुवृत्तिर्भवति सुपिच इति सूत्रे। तेन अदन्तादङ्गात् यादौ अदन्ताङ्गस्य दीर्घः स्यात् यादौ सुपि परे। एवं रूपेण अत्र तु दीर्घः स्यादेव। तदा उच्यते तत्र एवं भूतमपि उदाहरणं वर्तते यत्र अदन्ताङ्गं न भवति, इकारान्तम् अङ्गं वर्तते। यथा अस्थीनि दधीनि, अस्थि अस्थिनि अस्थीनि इति भवति। दधि दधिनि दधीनि इत्यत्र। अत्र एवमेव प्रिय सखि प्रिय सखी प्रिय सखीन् इति भवति। अत्र किं स्यात्? अत्र तु दीर्घः न भवितुमर्हति। सुपिच इति सूत्रेण कथं? यतोहि अदन्ताङ्गस्य दीर्घं करोति। अयं तु अत्र अदन्ताङ्गने इदन्ताङ्गं वर्तते। कथम् अत्र स्यात्? अतः तदर्थं तत्र तत्र पराद्यवयवस्य करणे अत्रापि हानि स्यात्। न लोपः, न लोपश्च न सिद्ध्यते। अग्ने त्रीते वाजिना त्रिशरस्ता ताता पिण्डानाम् अयमपि प्रयोगः तादृशः यः पूर्वे समागतः स एव अत्रापि न लोपः प्राप्यते सूत्रेण अत्र न लोपः न स्यात्। छन्दसि बहुलम् इति तस्य इत्यस्य लोपे कृते सति। अनुस्वारः अत्रापि अनुस्वारः अपि न सिद्ध्यति। विषन्तपः परन्तपः अनुसरतः लित्यनुस्वारः न प्राप्नोति। तत्रापि अयं विचारः तु पूर्वं समागतः स एव अत्रापि उच्यते। मा भूदेव नश्चापदान्तस्य झल् इत्यनुस्वारः भविष्यति। यस्तर्हि न झल्परः बहं लिहा अभ्रं लिहा अत्र आवश्यकः भवति। फलतः अत्र अनुस्वारस्य दोषः वर्तते। शीवाय नकार प्रतिषेधः शीवाय नकार प्रतिषेधो वक्तया त्रिपुणि जतुनि तुरुम्बुरुणि सनुमकस्य शीभावः स्यात्। अत्र कः दोषः? अर्थात् शीभावः अत्र नुम् विशिष्टस्य स्यात्। यदा परादिति स्यात् तस्य अवयवः स्यात्। तर्हि जसः औङ्गः अवयवत्वात् सम्पूर्णस्य नौ इत्यस्थाने शी इति स्यात्। तेन तत्र त्रिपुणि जतनि तुरुम्बुरुणि इति रूपाणां सिद्धिरेव न स्यात्। तदा उच्यते अत्रापि दोषः नास्ति। यतोहि तत्र वर्तते परिभाषा वर्तते निर्दिश्यमानस्यादेशाः भवन्ति। निर्दिश्यमानं किं वर्तते? निर्दिश्यमानम् अत्र तत्र औ वर्तते। अतः नपुंसकाच्च विहितः यः औ तस्य स्थाने नुम् स्यात्। अतः न भविष्यति। तो यस्तर्हि निर्दिश्यते तस्य न प्राप्नोति। अनेन किं स्यात्? निर्दिश्यमानः कः वर्तते? शी इति वर्तते। किन्तु तस्य स्थाने नुम् न भविष्यति तस्य विषये।
औ न भविष्यति। कथं न भविष्यति? औ औ औ औङ्गः स्थाने ष्टि कथं न भविष्यति? यतोहि मध्ये तत्र नकारस्य व्यवधानः। तत्र प्रकृतेः परः यः शी औ तत्स्थाने शी इति भवति इति तत्र नपुंसकाच्च इति सूत्र नपुंसकात् विहितः यः औ तत्स्थाने। तो नपुंसकात् विहितः नपुंसकात् अव्यवहितः यः औ तत्स्थाने शी भवति। अत्र नकारस्य व्यवधानं तत्र व्यवहितत्वं स्यात्, अव्यवहितं न स्यात्। तो एवं रूपेण अत्र एते दोषाः दत्ताः सन्ति। तो एतेषु दोषेषु सत्सु तत्र परादित्वं तत्र मितागमस्य न कर्तुं शक्यते। एवं तर्हि पूर्वान्तः करिष्यते। तृतीयः पन्थाः अत्र दत्तः वर्तते। अत्र कश्चन दोषः अस्ति न वा इति तावत् विचारः। भाष्यकारः अत्र यं विचारं विदधाति तस्मिन् विषये वार्तिककारः वदति, दोषं वदति किञ्चित्। पूर्वान्ते नपुंसकोपसर्जन ह्रस्वत्वं द्विगुस्वरश्च। पूर्वान्त स्वीकारेऽपि दोषाः सन्ति। के दोषाः सन्ति? नपुंसकोपसर्जन ह्रस्वत्वं द्विगुस्वरश्च। अत्र दोषद्वयम्। यदा पूर्वान्तः नपुंसकोपसर्जन ह्रस्वत्वं द्विगुस्वरश्च न सिद्ध्यति। कथं? नपुंसकोपसर्जन ह्रस्वत्वं आराशस्त्रिणी धानाशस्कुलिनी निष्कौशाम्बिनी निर्वाराणसिनी। अत्र कः दोषः, कथं दोषः आपतति तावत् विचारणीयम्। यथा तत्र आराशस्त्रिणी अत्र वर्तते। अत्र आराशस्त्री इति शब्दः, शस्त्री शब्दः, शस्कुली इति शब्दः वर्तते। अत्र किं भवति? अत्र धानाशस्कुलिनी या एवं रूपेण ये प्रयोगः तत्र शस्कुली, आराशस्त्री, कौशाम्बी, वाराणसी एते सर्वे शब्दाः तत्र ईकारान्तः स्त्रीलिङ्गाः सन्ति। किन्तु यदा अत्र समासः भवति तो तस्मिन् समये अत्र किमस्ति? धाना च शस्कुली च इति समाहारद्वन्द्वः, एवमेव आरा च शस्त्री च अत्रापि समाहारद्वन्द्वः। तो समाहारद्वन्द्वे किं भवति? यत् एकवचनं नपुंसकत्वञ्च। तो अत्र किं स्यात्? आरा च शस्त्री च धाना च शस्कुली च। अत्र अनयोः समाहारः, समाहारे सति समाहारे नपुंसकं नपुंसकत्वं स्यात्। नपुंसकावस्थायाम् अत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वः भवति। अत्र नपुंसकोपसर्जन ह्रस्वम् अत्र न भवेत्। कथं न स्यात्? यतोहि अत्र औ इति परे भवति, मध्य अत्र यदा नुम जायते, यतोहि आराशस्त्री इति शब्दः वर्तते, नपुंसकलिङ्गोऽपि वर्तते, आराशस्त्री इति जायते। यदा औ विभक्ति भवति आराशस्त्री औ इति जायते। अत्र नुम भवति। नुम तत्र पूर्वस्य अन्तः भवति। तो पूर्वस्य अन्तः यदा भवति तर्हि अत्र तत्र स्त्रीलिङ्ग अस्त्येव नहि, सः दीर्घः अस्त्येव नहि, नकारान्तः वर्तते आराशस्त्री शब्दः। तर्हि कथं स्यात् अत्र ह्रस्वः? एवं तत्र धाना शस्कुली इत्यादि। निष्कौशाम्बी इत्यत्रापि निर्गतः कौशम्ब्याः या सा या ये ते इति विग्रहेऽपि अत्र निष्कौशाम्बी शब्दः अत्रापि ह्रस्वः भवति। तत्रापि ह्रस्वः न स्यात्। कथम्? अत्रापि नान्तः स्यात्, तस्य दीर्घान्तः स्यादेव नहि, तदा कथं ह्रस्वः स्यात्? तो अत्र एवं रूपेण अत्र
दोषः भवति पूर्वान्तवद् भावे। यदा पूर्वान्तवद् भावः न भवति परादिः भवति चेत् तर्हि अत्र ह्रस्वः स्यात्। तेन आरा शस्त्रीणि धाना शस्कुलिनी निष्कौशाम्बिनी निर्वाराणसिनी एवं एते प्रयोगाः सर्वे सिद्धाः स्युः। द्विगुस्वरः अपि न सिद्ध्यति। पञ्चारत्निनी दशारत्निनी अत्रापि तत्र द्विगुसमासः अत्र भवति। द्विगुसमासस्य सत्त्वात् अत्र इगन्तकाल कपाल भगाल इत्यादि सूत्रेण अत्र पूर्वपद प्रकृतिस्वरस्य प्राप्तिर्भवति। सः अत्र स्वरसिद्धिः न स्यात्। नुमिकृते अनजन्तत्वात् एते विधयः न प्राप्नुवन्ति। अतः एतेषां विधानं कथं स्यात्? फलतः पूर्वान्तवद्भावकरणेऽपि अर्थात् पूर्वान्तस्वीकारेऽपि तत्र दोषः एवं सर्वत्र दोषः पतति। कार्तिककारः एतस्य सर्वस्य दोषस्य परिहारं वदति। न वा बहिरङ्गलक्षणत्वात् न वा एष दोषः। किं कारणं? बहिरङ्गलक्षणत्वात्। बहिरङ्गानुम् अन्तरङ्गा एते विधयः। यतो हि अत्र नकारः नुम् यः वर्तते अत्र नुम् भवति। अत्र नपुंसक अत्र तो यह नुम् विधानं सह तत्र प्रकृतिं विभक्तिं च अपेक्षते। यह ह्रस्व यद् ह्रस्व विधानं तत् केवलं नपुंसकं लिंगमेव तत्र केवलं वाञ्छति। तो अंतर्भूत निमित्तकत्वम् अंतरंगत्वम् बहिर्भूत निमित्तकत्वम् बहिरंगत्वम्। तो अंतर्भूत निमित्तकत्वम् अत्र कस्य सिद्ध्यति? नपुंसकोपसर्ग ह्रस्वस्य सिद्ध्यति, स्वरस्य सिद्ध्यति। अतः तत्र दोषः न जायते। फलतः किं जायते? एतानि कार्याणि पूर्वं भवन्ति अनन्तरं नुम् भवति। अत्र न कश्चन दोषः। अदेव भाष्यकारः अत्र समादधाति। बहिरङ्गलक्षणात् बहिरङ्गानुम् अन्तरङ्गाः एते विधयः असिद्धं बहिरङ्गमन्तरङ्गे द्विगुस्वरे भूयान् परिहारः। संघात भक्तः असौ नोत्सहते अवयवस्य इगन्ततां विहन्तुम्। अर्थात द्विगुस्वरः अत्र संघात भक्तः असौ अर्थात समुदायम् आदाय अत्र द्विगुस्वरस्य प्राप्तिर्भवति। अतः अवयवस्य इगन्ततां विहन्तुं न शक्नोति इति कृत्वा द्विगुस्वरः स्वयं भविष्यति। तो एवं भूतं समाधानम् अत्र भगवता भाष्यकारेण दत्तम्। एतस्य सूत्रस्य विषये तत्र अयं सिद्धान्तः अत्र स्थापितः यत् यः मित् अत्र भवति सः पूर्वस्यैव अन्त्यावयवत्वेन स्वीक्रियते। तत्र परस्य आद्यवयवत्वेन अथवा भक्तत्वेन न स्वीक्रियते। तो इत्थं भूयान् विचारः एतस्मिन् सूत्रे भगवता भाष्यकारेण विहितः। यतो हि समयः तत्र अल्पः वर्तते येन अन्यस्य सूत्रस्य घ्रस्वादेशे इत्यस्य विचारः न भवितुमर्हति। कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः।